ಯಶ್ಛಂದಸಾಂ ವೃಷಭೋ ವಿಶ್ವರೂಪಃ ಛಂದೋಭ್ಯೋऽಧ್ಯಮೃತಾತ್ ಸಂಬಭೂವ ಸ್ವಮೇಂದ್ರೋ ಮೇಧಯಾ ಸ್ಪೃಣೋತು ಅಮೃತಸ್ಯ ದೇವಧಾರಣೋ ಭೂಯಾಸಂ ಶರೀರಂ ಮೇ ವಿಚರ್ಷಣಂ ಜಿಹ್ವಾ ಮೇ ಮಧುಮತ್ತಮಾ ಕರ್ಣಾಭ್ಯಾಂ ಭೂರಿ ವಿಶ್ರುವಂ ಬ್ರಹ್ಮಣಃ ಕೋಶೋऽಸಿ ಮೇಧಯಾ ಪಿಹಿತಃ ಶ್ರುತಂ ಮೇ ಗೋಪಾಯ ಆವಹಂತಿ ವಿತನ್ವಾನಾ ಕುರ್ವಾಣಾ ಚೀರಮಾತ್ಮನಃ ವಾಸಾಗಂಸಿ ಮಮ ಗಾವಶ್ಚ ಅನ್ನಪಾನೇ ಚ ಸರ್ವದಾ ತತೋ ಮೇ ಶ್ರಿಯಮಾವಹ. ಹರಿ ಓಂ. ಸರ್ವೇಭ್ಯೋ ನಮಃ. ಯಥಾ ಭಗಿನಿ ಉಕ್ತವತಿ ತಥಾ ಆದೌ ಮಯಾ ರಚಿತಂ ಏಕಂ ಪದ್ಯಂ ಅಹಂ ಆದೌ ಗಾಯಾಮಿ, ಭವಂತಃ ಸರ್ವೇಪಿ ಅನುಗಾಯಂತು ಇತಿ ಪ್ರಾರ್ಥಯೆ. ಸಂಸ್ಕೃತ ಭಾಷಾ ಸುಲಭತಮಾ ಪಠಿತುಂ ವದಿತುಂ ಸುಕರತಮಾ ರಾಮಾಯಣಮಿತಿ ರಮ್ಯಕಥಾ ವಲ್ಮೀಕೋದ್ಭವ ಮುನಿಕಥಿತಾ ವ್ಯಾಸವಿರಚಿತಂ ಮಹಾಭಾರತಂ ಸದಾ ಪಠ್ಯತಾಂ ರಸಭರಿತಂ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸುಲಭತಮಾ ಪಠಿತುಂ ವದಿತುಂ ಸುಕರತಮಾ ಶಂಕರ ರಾಮಾನುಜ ಮಧ್ವಾನಾಂ ದರ್ಶನ ಕಾನನ ಮೃಗರಾಜಾನಾಂ ಗ್ರಂಥಾ ನಿತ್ಯಂ ವಾಚ್ಯಂತಾಂ ಆತ್ಮವಿಚಾರಾ ಜ್ಞಾಯಂತಾಂ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸುಲಭತಮಾ ಪಠಿತುಂ ವದಿತುಂ ಸುಕರತಮಾ ಕಾಳಿದಾಸ ಕವಿವರ್ಯ ಲಾಲಿತಾ ಭಾಸ ಬಾಣ ಭವಭೂತಿ ಪಾಲಿತಾ ಜಗನ್ನಾಥ ಬುಧ ರಾಜ ರಕ್ಷಿತಾ ಸಕಲ ಲೋಕ ಜನನಿಕರ ಶಿಕ್ಷಿತಾ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸುಲಭತಮಾ ಪಠಿತುಂ ವದಿತುಂ ಸುಕರತಮಾ ಪಂಡಿತ ವಂದಿತ ಪದಮಾಲಾ ಖಂಡಿತ ದುರ್ಜನ ಕಟುಖೇಲಾ ಮಂಡಿತ ಸಜ್ಜನ ಮೃದುಲೀಲಾ ದಂಡಿತ ರಿಪುಬಲ ವಿಷಜಾಲ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸುಲಭತಮಾ ಪಠಿತುಂ ವದಿತುಂ ಸುಕರತಮಾ. ಅಸ್ಯ ಗೀತಸ್ಯ ಅರ್ಥಃ ಅತೀವ ಸುಲಭಃ, ತಸ್ಮಾತ್ ನ ವರ್ಣಯಾಮಿ. ಅವಶಿಷ್ಟः ಭಾಗः
भाषणस्य अन्ते मया पुनः पाठयिष्यते। अद्य मम हृदयस्य अतीव प्रसन्नता, महान् सन्तोषः। किमर्थमिति चेत् न केवलं संस्कृतपाठशालायां, न केवलं संस्कृतविश्वविद्यालये, अपि तु अन्यत्रापि संस्कृतस्य श्रवणं भवतु, कथनं भवतु, जनेषु संस्कृतप्रीतिः उत्पादनीया। बहवः संस्कृतज्ञानवन्तः सन्ति, किन्तु तेषु संस्कृतप्रीतिः अस्ति वा न वा इति प्रश्नः। अद्य वयम् अपेक्षामहे जनेषु संस्कृतप्रीतिः बोभवीतु, सम्यक् जायताम् इति अस्माकम् आशा। अतः अखिलभारतीयसाहित्यपरिषदः एकः संस्कृतप्रकारः एतादृशं कार्यं करोति इति महतः सन्तोषस्य कारणम्। भारतदेशस्य एकैकोऽपि जनः, सः ब्राह्मणो वा भवतु, क्षत्रियो वा भवतु, मुसलमानो वा भवतु, अन्यधर्मावलम्बी वा भवतु, किन्तु भारते जातः। अतः अस्मिन् देशे जातेन एकैकेनापि संस्कृतम् अध्येतव्यं, संस्कृते भाषितव्यं, संस्कृते व्यवहर्तव्यं, संस्कृते एव कलहः कर्तव्यः। भार्यया साकं सरससल्लापः यथा संस्कृते क्रियते, तथा कलहोपि संस्कृते एव क्रियताम् इति अस्माकं प्रार्थना। अतः एतादृशे दिवसे अस्माभिः तादृशः सङ्कल्पः आधेयः। केवलं पुरुषाः संस्कृतं भाषन्ते इति न। बिल्हणः स्वकाव्ये वदति, ब्रूमः सारस्वतकुलभुवः किं विधे कौतुकानां यत्रानेकाद्भुतगुणकथाः कीर्णकर्णामृतस्य यत्र स्त्रीणामपि, न केवलं पुरुषाणां, स्त्रीणामपि, यत्र स्त्रीणामपि किमु वक्तव्यं, यत्र स्त्रीणामपि किमपरं जन्मभाषावदेव। यथा अस्माकं जन्मभाषा कन्नडभाषा वा भवतु, तेलुगु भाषा वा भवतु, तथा प्रत्यावासं प्रतिगृहमपि संस्कृतं प्राकृतं च विलसति इति काश्मीरदेशस्य विषये तेन उक्तं। तस्मिन् काले तथा आसीत्। काश्मीरदेशे ललितादित्यः इति महान् राजा, तस्य पौत्रः जयसिंहः सर्वत्रापि संस्कृतं प्रसारयितुम् एतादृशं सङ्कल्पं कृतवान्। भारतदेशे ये ये श्रेष्ठाः पण्डिताः सन्ति, तान् सर्वान् काश्मीरदेशे अहं स्थापयामि। तदैव उद्भटः महता वेतनेन तत्र आहूतः। अत एव 12शतमान अन्तिमदिनं यावत् भारतदेशस्य, समग्रस्य भारतदेशस्य संस्कृतिकेन्द्रं, संस्कृतकेन्द्रं, ज्ञानकेन्द्रं काश्मीरदेशे एव आसीत्। तथा इदानीं समस्तं भारतं साहित्यमयं, शास्त्रमयं, विद्यामयं, संस्कृतमयं कर्तुम् अखिलभारतसाहित्यपरिषत् दीक्षां स्वीकृतवती। तस्याः दीक्षायाः परिणामेन अत्र सद्विद्याशालायां वयं सर्वे उपस्थिताः। अस्याः शालायाः आरम्भः संस्कृतपाठशालारूपेण अभूत्। अत्र वस्तुतः आरम्भे संस्कृतपाठशाला एव आरब्धा। अतः तत्र तिरुमलाचार्याः श्रेष्ठाः विद्वांसः तदानीम् अत्र बभूवुः। तैः न केवलं संस्कृतं पाठितं, संस्कृतभाषायां
ग्रन्थाः अपि विरचिताः तादृशाः महात्मानः अस्याः सद्विद्याशालायाः संस्थापकाः। अतः अत्र एतादृशः कार्यक्रमः संस्कृतप्रकारस्य प्रवर्तते इति महतः सन्तोषस्य अपारस्य प्रमोदस्य कारणमिदम्। तत्र अहम् आज्ञापितः संस्कृतभाषायां मुक्तकसाहित्यम् इति विषयम् अधिकृत्य भाषितुं। संस्कृतभाषायां मुक्तकानि सुभाषितानि इति कथ्यन्ते। तादृशसुभाषितानि लोके सर्वत्रापि प्रसिद्धानि। एकैकस्यापि संस्कृतविद्यार्थिनः मुखे सुभाषितानि बहूनि भवन्ति। तत्र पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नबुद्धिर्विधीयते इति वदन्ति। वस्तुतः रत्नं किम् इति चेत् प्रथमं जलं पिबामि। जलमेव मुख्यं रत्नं। तद्विना वयम् एकं दिनमपि जीवितुं न शक्नुमः। वृक्षः अपि पक्षी अपि प्राणी अपि वन्यजन्तुरपि जलम् अपेक्षते। तस्मात् जलं प्रथमं रत्नं। तदनन्तरम् अन्नं विना ये प्रायशः 10 दिनानि वा 15 दिनानि वा वयं जीवेम, तदनन्तरं तु जीवितुं न शक्यते। प्रतिदिनमपि सन्तोषस्य कालः कः इति चेत् यदा पत्नी प्रातराशम् अन्नम् आनयति तदानीमेव सन्तोषस्य कालः। अतः द्वितीयं रत्नम् अन्नं। तृतीयं रत्नं किमिति चेत् विदुषां मुखात् सुभाषितानां श्रवणम्। उत्तमं सुभाषितं यदा श्रूयते तदा जीवस्य सार्थक्यम्। अन्नेन जलेन वयमपि जीवामः, प्राणिनः अपि जीवन्ति, किन्तु मनुष्याणां को विशेषः इति चेत् तत्र प्राणिषु नास्ति, किन्तु मनुष्येषु सुभाषितं वर्तते तस्य श्रवणात्। तादृशस्य सुभाषितस्य मुक्तकस्य स्वादिमा मधुरिमा माधुर्यं कीदृशम् इति चेत् कश्चन वदति, किं वा काव्यरसस्वादुः किं वा स्वादीयसी सुधा इति। काव्यस्य रसः सः स्वादिष्टो वा? स्वर्गे अमृतं दीयते, अमृतस्य सुधा इति नाम। सा सुधा स्वादीयसी वा सुभाषितं स्वादीयो वा इति प्रश्नः। तत्र वदति कविः, वयं भूमौ निवसामः, सुभाषितं शृण्मः। देवाः स्वर्गे वसन्ति, ते अमृतं पिबन्ति। वयम् अमृतं न पीतवन्तः, ते सुभाषितं न श्रुतवन्तः। कथं वा निर्णयः कर्तुं शक्यते इति। एवं महतां कवीनाम् एतादृशेषु सुभाषितेषु तादृशः उत्कर्षः वर्तते। एकैकस्यापि सुभाषितस्य एकैकस्यापि मुक्तकस्य श्रवणेन आनन्दः जायते। तत्र मुक्तकं नाम किं? मुक्तकशब्दस्य कोऽर्थः? मुक्ता इति शब्दस्य कन्नडभाषायां मुत्तु इति कथयन्ति। मुत्तु इति पत्न्यै दीयमानं चुम्बनं, तस्यापि कन्नडभाषायां वर्तते। तदत्र न उद्दिष्टम्। अत्र तु मुत्तु इत्यस्य पर्ल् इति आङ्ग्लभाषायां कथयन्ति खलु। तस्य तादृशस्य संस्कृतभाषायां मौक्तिकं
इति नाम। मुक्ता मौक्तिकम् इति नाम। मौक्तिकं यथा सर्वेषामपि मूल्यवत् सर्वेषामपि आनन्दं जनयति, तथा यद् वचनं सर्वेषामपि आनन्दं जनयति मुक्तकवत् सुन्दरं वर्तते, तत् मुक्तकं। मुक्ता इव मुक्तकम् इति स्वादृश्यार्थे कप् प्रत्ययः तत्र आगतः, तस्मात् मुक्ता इव मुक्तकम् इति। अन्यः अर्थः वर्तते, मुक्तविश्वविद्यानिलय इत्यादि कथयन्ति खलु, तथा यत् न केवलं सन्दर्भेण बद्धम् अपि तु स्वतन्त्रं भवति, तस्य मुक्तकम् इति नाम। तस्मात् तादृशमुक्तकमपि इदानीं कस्मिंश्चित् ग्रन्थे वर्तते, किन्तु यत्र क्वापि तत् प्रयोक्तुं शक्यते, तादृशं सुन्दरं वाक्यं मुक्तकम् इति कथ्यते। तस्यैव सुभाषितम् इति संस्कृतभाषायाम् अधिकः प्रयोगः वर्तते। तादृशमुक्तकानि महतां कवीनां, कालिदासः, भासः, बाणः इत्यादीनां कवीनां वाक्षु बहूनि तादृशानि मुक्तकानि भवन्ति। तत्र उदाहरणरूपेण किञ्चित् गृह्णीमः चेत् कालिदासस्य एकं पद्यम् उदाहरामि। मरणं प्रकृतिशरीरिणां विकृतिर्जीवितमुच्यते बुधैः क्षणमप्यवतिष्ठते श्वसन् यदि जन्तुर्ननु लाभवानसौ। तत्र लोके यः यः जीवति तस्य क्षणे क्षणेपि मृत्युः कदा भवति इति वक्तुं न शक्यते। वक्ता सभायाम् उच्चैः वक्तुम् आरभते, किन्तु तत्रैव निपतति, तत्रैव प्राणान् त्यजति। एतदपि वयं पश्यामः। कस्मिन् क्षणे मरणं भवति इति वक्तुं न शक्यते। तस्मात् मरणमेव प्रकृतिः। जीवनम् इति यद्वर्तते तत् केवलं विकृतिः, विकारः एव। विकृतिर्जीवनमुच्यते बुधैः। तस्मात् कः पाठः अस्माभिः ज्ञातव्यः इति चेत् वदति कालिदासः, क्षणमपि अवतिष्ठते श्वसन् यदि जन्तुर्ननु लाभवानसौ। अस्माकं जीवनस्य एकैकः क्षणः अपि अतीव मूल्यवान्। एकैकस्यापि क्षणस्य मूल्यं ज्ञातव्यम् अस्माभिः। जीवनस्य अन्तः यदा भवति तदा श्रेष्ठाः वैद्याः अपि एकं क्षणं दातुं न शक्नुवन्ति। तस्मात् क्षणस्य एकैकस्यापि तादृशं मूल्यं वर्तते। अतः भगवता अस्मभ्यं यद् आयुष्यं दत्तं तस्य आयुष्यस्य व्यर्थत्वं मा भूत्। एकैकः अपि क्षणः योग्यरूपेण अस्माभिः रक्षणीयः, व्यर्थः न करणीयः इति पाठः तत्र ज्ञायते। एतादृशं पद्यं मुक्तकं किमर्थमिति चेत् तत्र कस्मिन् सन्दर्भे तदागतम् इति अन्यत्। रघुवंशे तत्र अजः इति महाराजः वर्तते। अजमहाराजः दशरथस्य पिता। तस्य भार्या इन्दुमती अतीव सुन्दरी, त्रैलोक्यसुन्दरी इन्दुमती। तया साकम् अजमहाराजः उद्याने अतीव हर्षेण आनन्देन चरति, सञ्चरति। तदा आकाशात् एका पुष्पमालिका तस्याः उपरि पतति। किन्तु सर्पः आकाशात् मम उपरि पतितः इति भावनया सा तस्मिन्नेव क्षणे म्रियते। तदा अतीव दुःखितः अजमहाराजः
तम अजमहाराजं सांत्वयितुं तस्मै सांत्वनां दातुं वसिष्ठ महर्षिः एकं शिष्यं प्रेषयति। सः शिष्यः इदं पद्यं वदति। मरणं प्रकृतिशरीरिणां विकृतिर्जीवितमुच्यते बुधैः। किमर्थं तथा प्राणः गतः इति चेत् सा इन्दुमती पूर्वरूपेण मूलरूपेण अप्सराः, स्वर्गे अप्सराः, सा अप्सराः कदाचित् कमपि दोषं कृतवती इति कृत्वा शप्ता, शापविषयीभूता। मया अल्पः अपराधः कृतः, किन्तु शापः कीदृशः? त्वं भूलोके गच्छ, स्वर्गलोके न प्रविश इति शापः। सा प्रार्थयते, मम अल्पः अपराधः, एतादृशः महान् दण्डः किमर्थः? तदा कथ्यते, यदा स्वर्गलोकस्य किमपि वस्तु त्वां स्पृशति तदा पुनः स्वर्गलोके आगच्छ इति। आकाशे नारदः गच्छति इन्द्रं दृष्ट्वा। इन्द्रः नारदाय पुष्पमालां समर्पितवान्। तया पुष्पमालया साकं नारदः आकाशे सञ्चरति। तदा वायुः महान् वाति स्म, अतः सा पुष्पमाला गलिता, भूमौ पतिता, अस्याः इन्दुमत्याः उपरि पतिता। स्वर्गलोकस्य वस्तु स्पर्शः जातः इति सा भूलोकं परित्यज्य गता इति तत्र कथा वसिष्ठेन कथ्यते। तस्मात् तादृशानि पद्यानि कवीनां काव्येषु अतीव सुन्दराणि रत्नप्रायाणि भवन्ति। केचन कवयः सुभाषितान्येव मुक्तकान्येव रचयित्वा ग्रन्थान् अरचयन्। भर्तृहरिः किं कृतवान्? नीतिशतकं नाम ग्रन्थं रचितवान्। तत्र कापि कथा नास्ति। यथा रघुवंशराजानां कथा वर्तते तथा नास्ति। प्रतिपद्यमपि मुक्तकमेव। सः नीतिशतकस्य आरम्भे श्लोकं रचयति। कीदृशं सुन्दरं श्लोकमिति पश्यन्तु। अज्ञः सुखमाराध्य सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं नरञ्जयति। लोके त्रिविधाः जनाः सन्ति। केचन बुद्धिमन्तः, जन्मतः एव तेषां बुद्धिः अतीव तीक्ष्णा वर्तते, सम्यक् जानन्ति। अन्ये केचन किमपि न जानन्ति, अज्ञाः भवन्ति। किन्तु अज्ञत्वं न दोषाय। अज्ञः अपि यदि कश्चित् विद्वान् बोधयति तदानीं जानाति। तस्य हृदयं तावत् मुक्तद्वारं वर्तते। तस्मात् विचारान् स्वीकर्तुं सः सिद्धः। अतः अज्ञः सुखमाराध्यः। सुखं तम् आराधयितुं, सुखं तं बोधयितुं शक्यते। आङ्ग्लभाषायां कथयन्ति क्लीन् स्लेट् इति। तत्र किमपि लेखितुं शक्यते। तथा अज्ञस्य मनसि अन्यत् किमपि नास्ति। तस्मात् तत्र नूतनः विषयः प्रवेशयितुं शक्यते। अज्ञः सुखमाराध्य सुखतरमाराध्यते विशेषज्ञः। यः बुद्धिमान्, यः विशेषान् जानाति, तस्य निमित्तमात्रः गुरुः। गुरुणा अन्यत् किमपि न कर्तव्यं, सुलभमेव बोधयति। अतः सुखतरम्, अधिकसुखेन तं बोधयितुं शक्यते। किन्तु लोके तृतीयकक्षायां केचन जनाः भवन्ति। अत्यल्पं ज्ञानं तेषां वर्तते, किन्तु अहमेव सर्वज्ञः, मत्समानः कोऽस्ति इति तेषाम् अहङ्कारः। ज्ञानलवदुर्विदग्धं तं बोधयितुं न केवलं गुरुः,
साक्षात् ब्रह्मापि आगत्य बोधयितुं न शक्नोति। ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति, तं बोधयितुं न शक्नोति इति वदति। एतादृशं वाक्यम् अतीव सर्वेषु सन्दर्भेषु उपयोक्तुं शक्यते। तादृशवाक्यानामेव सङ्ग्रहः तत्र नीतिशतकम् इति रूपेण तेन रचितः। सः वदति, कदाचित् यः पर्यटन् शशविषाणमासादयेत्। शशः इति कन्नडभाषायां मल इति कथ्यते। तादृशस्य प्राणिनः शिरसि शृङ्गं नास्ति। लोके क्वापि अमेरिकादेशं गच्छन्तु, आफ्रिकादेशं गच्छन्तु, किन्तु लोके क्वापि शशस्य शृङ्गं नास्ति। किन्तु कविः वदति, यदि प्रयत्नः क्रियते तर्हि लोके बहु पर्यटनं कृत्वा कदाचित् शशविषाणमपि लभ्यते। लभेत सिकतासु यत्नतः तैलमपि यत्नतः पीडयन्। सिकताः इति मरळु इति कन्नडभाषायां कथयन्ति। तादृशसिकतास्वपि अतीव कष्टेन यदि मर्दनं क्रियते तदा सिकताभ्यः अपि तैलं प्राप्तुं शक्नुयात् कदाचित्। वस्तुतः लोके तथा नास्ति, किन्तु तदपि कर्तुं शक्येत। किन्तु प्रतिनिविष्टमूर्खजनं न आराधयेत्। ये मूर्खाः एवमेव येन केनापि कारणेन अस्माकं निर्णयम् अन्यथा न कुर्मः इति केचन हठं कुर्वन्ति। तादृशान् उद्दिश्य वदति, तादृशानां कदापि बुद्धिः अन्यथयितुं न शक्यते। एवं 100 पद्यानि नीतिशतके भवन्ति। तथैव वेदान्तदेशिकाः इति अतीव प्रसिद्धाः विद्वांसः श्रीवैष्णवब्राह्मणाः रामानुजाचार्याणां शिष्याः वेदान्तदेशिकाः। 13-14 च शतमाने ते बभूवुः। तैः एतादृशपद्यानां रचनां कृत्वा एकः ग्रन्थः निर्मितः, सुभाषितनीवी इति। तत्र कीदृशानि सुन्दराणि मुक्तकानि भवन्ति पश्यन्तु। पश्यति परेषु दोषान् असतोपि सतोपि नैव गुणं सतोपि नैव गुणान् विपरीतमिदं स्वस्मिन् महिमा मोहाञ्जनस्यैषः इति। तत्र जनानां स्वभावः कः इति चेत् अन्येषु जनेषु दोषाः न भवन्ति चेदपि कथञ्चित् अयं दोषः वर्तते इति दर्शयितुं जनाः प्रयतन्ते। जनानां स्वभावः तादृशः। पश्यति परेषु दोषान् असतोपि अविद्यमानानपि दोषान् ते पश्यन्ति। सतोपि नैव गुणान्। अस्मिन् दिने अयं वक्ता सम्यक् उक्तवान् इति कथयितुं जिह्वा न चलति, किन्तु तस्य भाषणे अस्माकं वैरस्यमेव जातम् इत्यादिकं दोषमेव उद्भावयितुं शक्नुवन्ति। जनानां स्वभावः एषः। पश्यति परेषु दोषान् असतोपि सतोपि नैव गुणान्। किन्तु स्वविषये तद्विपरीतं। ये गुणाः न सन्ति तादृशानपि गुणान् आत्मनि आरोप्य कथयन्ति। विद्यमानानपि दोषान् न आविष्कुर्वन्ति। परेषु दोष आविष्करणं गुण आच्छादनं, स्वस्मिन् गुणानाम् आविष्करणं
दोषाणाम् आच्छादनम् इति जनानां स्वभावः एतादृशः वर्तते इति वेदान्तदेशिकाः तथा कथयन्ति। संस्कृतभाषायां सुभाषितानि शतशः सहस्रशः लक्षशः कोटिशः भवन्ति। तेषां सुभाषितानां ग्रन्थमेव संग्रहग्रन्थमेव बहवः कृतवन्तः। सुभाषितरत्नमाला, सुभाषितरत्नहारः, सुभाषितरत्नभाण्डागारम् इति नानारूपेण अन्येषां कवीनाम् अत्युत्तमानि पद्यानि संगृह्य तैः ग्रन्थाः रचिताः। अतः संस्कृतभाषायां येषां रुचिः वर्तते तैः सर्वैरपि एतादृशानि मुक्तकानि आदर्तव्यानि। एतादृशमुक्तकानां सङ्ग्रहः रक्षणीयः। यदि यस्य कस्यचित् मुखे सुभाषितं नास्ति तर्हि यदा सः वृद्धः भवति तदा तस्य पौत्राः प्रपौत्राः वा पृच्छन्ति किमपि उच्यतां स्वारस्यमयम् इति। तदा सः किं वदति? मया क्वचन विवाहमण्डपे गतं, तत्र माङ्गल्यबन्धनादि सञ्जातं। तदनन्तरं तु अहं संस्कृतज्ञः इति ज्ञात्वा आगत्य माम् अपृच्छन्, किमपि एकं पद्यं कथ्यताम्, अस्माभिः अज्ञातं स्वारस्यमयम् एकं पद्यं कथ्यताम्। तदानीम् अहम् अवदम्, लोके जनाः वस्त्रं न मुख्यम् इति वदन्ति। वस्त्रं न मुख्यं, शीलमेव मुख्यं, ज्ञानमेव मुख्यम् इति। तथापि व्यक्तेः गौरवं वस्त्रमपि अवलम्बते। किं वाससा तत्र विचारणायां वाससा वस्त्रेण किम् इति चेत् विचारणायां सम्यक् विचारः क्रियते चेत् वासः प्रधानं खलु योग्यतायाः। अयं श्रेष्ठः पण्डितः स्यात्, अयं श्रेष्ठः वक्ता स्यात् इत्यादि जनाः कदा जानन्ति? तादृशवस्त्रं ज्ञात्वा जानन्ति। किं वाससा तत्र विचारणायां वासः प्रधानं खलु योग्यतायाः। तत्र कथं ज्ञातमिदम् इति चेत् कविः चमत्कारेण वदति, पीताम्बरं वीक्ष्य ददौ स्वकन्यां चर्माम्बरं वीक्ष्य विषं समुद्रः इति। तत्र समुद्रमथनवेलायां समुद्रः राजः वर्तते, तस्य पुत्री लक्ष्मी, तस्याः विवाहः कर्तव्यः इति तस्य चिन्ता। आगतेषु देवेषु कः श्रेष्ठः कः वरः इति पश्यति। तत्र विष्णुः अतीव उत्तमं चीनाम्बरं पीताम्बरं धृत्वा स्थितः। पीताम्बरं वीक्ष्य ददौ स्वकन्यां। लक्ष्म्याः विवाहः विष्णुना साकं जातः। अयं शिवस्तु दिगम्बरः चर्माम्बरः, तत्र हालाहलविषं समुत्पन्नं समुद्रमथनवेलायाम्। एतत् कस्मै देयं? तत्र तिष्ठति कश्चन चर्माम्बरः, तस्मै दीयताम् इति कृत्वा तस्मै दत्तम्। अतः वस्त्रमपि मुख्यम् इति एतादृशं मुक्तकम् अहं श्रावितवान्। सर्वेपि सन्तुष्टाः। अतः वदामि, भवद्भिः सर्वैरपि श्रेष्ठानां मुक्तकानां सङ्ग्रहः शिरसि धारणीयः। यदा सन्दर्भः उत्पद्यते तदनुसारेण
सर्वदापि समयानुसारि वचनं गौरवम् आनयति। तस्य सन्दर्भः नास्ति चेत् न कोऽपि गणयति, किन्तु यादृशसन्दर्भे यादृशं वाक्यं वक्तव्यं तादृशम् अस्माभिः ज्ञातव्यं। भवद्भिः सर्वैरपि मुक्तकानां सङ्ग्रहः बुद्धौ पुस्तके अस्ति, किन्तु केवलपुस्तकविद्यया प्रयोजनं नास्ति, मस्तके या विद्या सा प्रयोजनवती। तथा मस्तके एतादृशानि मुक्तकानि धार्यन्ताम् इति प्रार्थ्य अहं विरमामि। नमः सर्वे। इदानीं यथा मया पूर्वमुक्तं तथा भवन्तः पश्यन्तु। तत्र अन्यदेकं पद्यम् अहं श्रावयामि, सर्वेपि अनुगायन्तु इति प्रार्थना। अर्पयामि सर्वदापि संस्कृताय सम्पदम्, तर्पयामि संस्कृतोक्तिकीर्तनेन जनपदम्, पोषयामि संस्कृतस्य कार्यशक्तिमद्भुताम्, घोषयामि संस्कृतस्य वैभवं सदाहितम्, अस्तु भारते सदापि देवभारती प्रभा, वेदशास्त्रसंस्कृतिं मुदावतात् इयं सभा, सुन्दरेण बन्धुरेण पदगणेन लौकिकान्, प्रेरयामि संस्कृतस्य वृद्धये जनायकान्, संस्कृतं गृहे गृहे प्रवर्धतां प्रवर्तताम्, संस्कृतस्य सौरभं वने वने प्रसार्यताम्, संस्कृतं समस्तलोकरक्षणाय सन्ततम्, शान्तिमन्त्रदेशिकं सदा समेधतां हितम्, अर्पयामि सर्वदापि संस्कृताय सम्पदम्, तर्पयामि संस्कृतोक्तिकीर्तनेन जनपदम्। सर्वेभ्यः धन्यवादाः।